इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतदेशः विस्तारवादस्य नैव अपितु विकासस्य भावनया कार्यं करोति। तेन अग्रिमपङ्क्तेः युद्धपोतत्रयं राष्ट्राय समर्पितम्। 77तमे सेना दिवसावसरे राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया संकटकाले भारतीय सेनायाः भूमिकायाः प्रशंसा कृता। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रसिद्धस्य तमिल कविनः तिरुवल्लुवर दिवसावसरे श्रद्धा कुसुमानि समर्पितानि। 10 राष्ट्रेभ्यः आगतानाम् 21 श्रद्धालूनां दलमेकं श्वः प्रयागराजस्थे त्रिवेणी संगमस्थले पवित्र महाकुम्भावसरे पवित्रावगाहनं विधास्यति। अपि च खो खो विश्वचषक स्पर्धायाम् अद्य भारतीय महिला दलम् इन्दिरा गान्धी क्रीडाङ्गणे ईरान देशीयेन दलेन सह पुरुष दलं च पेरू देशीयेन दलेन सह क्रीडिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य विषयेऽस्मिन् बलं दत्तं यत् भारतदेशः विस्तारवादी नास्ति, अपितु विकासस्य भावनया कार्यं करोति। तेनोक्तं यत् भारतेन सर्वदैव हि अनावृत्त सुरक्षित समावेशेन समृद्धस्य च हिन्द प्रशान्त क्षेत्रस्य समर्थनं विहितमस्ति। सः मुम्बय्यां नौसेना डाकयार्ड इत्यत्र त्रयाणाम् अग्रिमपङ्क्तेः नौसैनिक युद्धपोतानां INS सूरत, INS नीलगिरि, INS वाघशीर इत्येतेषां च राष्ट्राय प्रदानानन्तरं तत्र स्थितं जनसमूहं सम्बोधयन् आसीत्। भारतस्य सागरीय स्थितिः नौसेनायाः गौरवकरम् ऐतिह्यं च आत्मनिर्भर भारताभियानाय दिवसोऽयं विशेष महत्वयुतमस्तीति ब्रुवन् प्रधानमन्त्री अवोचत् यत् छत्रपति शिवाजी महाराज वर्येण भारते नौसेनायै एका नूतना शक्तिः नवीना च दृष्टिः प्रदत्ता। प्रधानमन्त्रिणा विषयेऽस्मिन्नपि बलं दत्तं यद् विषयोऽयं गर्वानुभूतेः अस्ति यत् त्रयाणाम् अग्रिमपङ्क्तीनां सेनानाम् आधारस्थलानि भारतेव निर्मितानि सन्ति। सहैव हि तेन सर्वेभ्यः हितधारकेभ्यः वर्धापनानि अपि प्रदत्तानि। प्रधानमन्त्रिणा एतदपि उक्तं यत् यदा तटीय देशानां विकासस्य चर्चा जाता तदा भारतेन सागरक्षेत्रे सुरक्षा विकासयोः मूलमन्त्रः प्रस्तुतः। प्रधानमन्त्रिणा अग्रे उक्तं यत् भारतदेशः हिन्द महासागर क्षेत्रे सर्वप्रथमतया प्रतिक्रियादातृदेशत्वेन समुद्भूतः। प्रधानमन्त्रिणा मेक इन इण्डिया इत्यभियानम् अग्रे नयनाय अपि सशस्त्र बलानि वर्धापितानि। तेन विषयेऽस्मिन्नपि प्रकाशः पातितः यत् भारतस्य रक्षोत्पादनं सपादलक्षकोटितोऽप्यधिक रूप्यकाणां सज्जतमस्ति। देशश्च शताधिकेभ्यः राष्ट्रेभ्यः रक्षोपकरणानि निर्यातयन् अस्ति। रक्षामन्त्री राजनाथ सिंह उक्तवान् यत् वर्षोऽयं रक्षाक्षेत्राय परिष्काराणां वर्षो वर्तते। वर्षान्तं यावत् रक्षाक्षेत्रम् अनेकान् परिष्कारान् स्वीकरिष्यति इति। महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् वर्यः, महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः, अन्ये च गणमान्यजनाः अवसरेऽस्मिन् समुपस्थिताः आसन्। सशस्त्र सेना दिवसावसरे राष्ट्रपति पदासीना द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी, सैन्य शक्तित्रय प्रमुखः जनरल अनिल चौहानश्च राष्ट्रस्य वीरभटेभ्यः, सम्मानितेभ्यः पूर्वभटेभ्यः, तेषां परिजनेभ्यश्च शुभाशंसाः अयच्छन्। राष्ट्रपतिना संकटे आपत्काले च भारतीय सैनिकानां कार्यस्य प्रशंसा कृता। स्वकीये सन्देशे राष्ट्रपतिना राष्ट्रिय सुरक्षायाः सुनिश्चयाय सेनायाः महत्वपूर्ण भूमिकायाम् अपि प्रकाशः पातितः। प्रधानमन्त्रिणा मोदिना उक्तं यत् प्रशासनं नैकविध परिष्कारैः सह आधुनिकीकरणे च ध्यानं दत्त्वा सशस्त्र बलेभ्यः तेषां परिजनेभ्यश्च कल्याणदानाय प्रतिबद्धम् अस्तीति।
सैन्यदलानां प्रमुखेण अनिल चौहानेनापि अवसरेऽस्मिन् भारतीय सेनायाः सर्वेऽपि वर्गाः वर्धापिताः। अद्य तिरुवल्लुवर दिवसः वर्तते। आसंसारं तमिल भाषा भाषिणश्च जनाः दिवसमिमं श्रद्धा भक्ति पुरस्सरं परिपालयन्ति। अवसरेऽस्मिन् प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रसिद्धस्य तमिल कविनः तिरुवल्लुवर दिवसावसरे श्रद्धा सुमनानि समर्पितानि। सञ्चार तन्त्रजाले सम्प्रेषिते सन्देशे प्रधानमन्त्रिणा उक्तं यत् तिरुवल्लुवरस्य पद्यानि तमिल संस्कृतेः राष्ट्रस्य दार्शनिक स्थातेश्च सारं प्रदर्शयन्ति। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। दशराष्ट्रेभ्यः आगतानां 21 श्रद्धालूनां दलमेकं श्वः प्रयागराजस्थे त्रिवेणी संगमस्थले पवित्र महाकुम्भव अवसरे पवित्रावगाहनं विधास्यति। अवसरेऽस्मिन् 15 लक्षाधिकानां वैदिक श्रद्धालूनां पवित्र स्नानस्य अपि सम्भावनास्ति। वस्त्रोद्योग मन्त्री गिरिराज सिंहः मेक इन इण्डिया इति अभियानं सिद्धरणनीतित्वेन आरेखितवान्। यद्धि भारतदेशम् एतस्मिन् प्रतिस्पर्धी विनिर्माण केन्द्रस्य रूपेण प्रादुर्भवने सहकरम् अस्ति। मन्त्रिवर्यः जर्मनी देशे चलायमानायां विपण्यां भारत शिविरस्य उद्घाटन प्रसंगे भाषमाणः आसीत्। तेन एतदपि प्रोक्तं यत् जर्मन देशीयाः प्रौद्योगिकिनः भारतदेशे विनिवेशं कुर्वन्ति चेत् एतत् उभाभ्यां राष्ट्राभ्यां स्वस्तिकरं भविष्यतीति। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे, कांग्रेस संसदीय दलस्य अध्यक्षा सोनिया गांधी च अद्य नवदिल्ल्यां दलस्य नूतन मुख्यालयस्य इन्दिरा भवन इत्येतस्य उद्घाटनं कृतवन्तौ। लोकसभायाः विपक्षी नेता राहुल गांधी, संसदः प्रियंका गांधी वाड्रा, दलस्य महासचिवः केसी वेणुगोपालः, अन्ये च वरिष्ठ नेतारः अपि अवसरेऽस्मिन् उपस्थिताः आसन्। अस्मिन् अवसरे प्रवदन् श्री खड़गे अवदत् यत् दलस्य नूतनः मुख्यालयः भारतीय राष्ट्रिय कांग्रेस दलस्य 40+ वर्षस्य गौरवपूर्ण इतिहासस्य प्रतीकम् अस्तीति। ऋतु विज्ञान विभागेन IMD इत्यनेन अनेक स्थानेषु आत्यन्तिक रूपेण सघन निहारस्य कारणेन दिल्ली NCR इति क्षेत्राय नारंग वारणिकी संचेतना प्रसारितास्ति। दिल्ल्याम् अद्य प्रातः 9 वादने दृश्यता 0 मीटर परिमितम् आसीत्। भारतीय रेलवे विभागानुसारि दिल्ली नगरं प्रति आगच्छन्ति 26 रेलयानानि 4 होरापर्यन्तं विलम्बेन प्रचलन्ति। तेषु गोरखधाम एक्सप्रेस, संपर्क क्रांति एक्सप्रेस, श्रम शक्ति एक्सप्रेस, महाबोधि एक्सप्रेस, अयोध्या एक्सप्रेस, तेलंगाना एक्सप्रेस, गोंडवाना एक्सप्रेस चेत्येतानि सम्मिलितानि सन्ति। इदानीं राष्ट्रिय राजधान्याम् इन्दिरा गांधी अन्ताराष्ट्रिय विमानपत्तने न्यूनदृश्यतायाः कारणेन अनेकानि विमानयानानि अपि विलम्बेन प्रचलन्तीति सूचनास्ति। ऋतुविभागेन एतदपि उक्तं यत् पञ्जाबे, हरियाणायां, बिहारे, झारखण्ड राज्ये, ओडिशायाम्, उपहिमालयीय पश्चिमवङ्गे, सिक्किमे देशस्य पूर्वोत्तर क्षेत्रेषु च अद्य रात्रौ प्रातःकाले च सघन कुज्झटिकायाः स्थितिः भवितुं शक्नोतीति। मध्यभारतस्य महाराष्ट्रस्य च उपरि न्यूनतमं तापमानम् आगामि दिनत्रयं यावत् 2-3 डिग्री सेल्सियस् इति पर्यन्तं वर्धितुं शक्नोति। खो खो विश्वचषक स्पर्धायाम् अद्य भारतीय महिला दलम् इन्दिरा गांधी क्रीडाङ्गणे ईरान देशीयेन दलेन सह क्रीडिष्यति। भारतीय पुरुष दलं च अद्य रात्रौ पेरू देशीयेन दलेन सह तस्मिन्नेव क्रीडाङ्गणे क्रीडिष्यति।